सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भुविं विश्वतो ऋत्वा अच्छतिष्ठदशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अदो जायङ्गश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोत्पवदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो वृष्पग्नं क्रामति शासनानशने अभि तस्मात् विराड जायत विराजो अधिपूरुषः च जातो अच्छरिच्छता पश्चात् भूमिमधोपुरः यत्पुरुषेण हविषाः एवायिग्नमदन्वत वसन्तो अस्यासीदाद्यं ग्रीष्म इद्मः शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसपदकृताः यजस्तस्मादजायत तस्मादस्मा अजायन्त एकेचो भयाततः गावो हजिग्निरे तस्माज्ञाता अजावयः यत्पुरुषं यतदुः कदिदाव्यकल्पयन् मुखमिगमस्य को बाहुः का पूर्वपादावुत्स्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु ततः यद्वैश्यः पद्यागं शूद्रो अजायत चन्द्रमामलशो जातः मरीचीनां पदमिच्छन्त वेदसः यो देवेभ्याहतपथि यो देवानां पुरोहितः पूर्वो यो देवेभ्य जातः अमोर्चाय ब्राह्मये प्रजं ब्राह्मं जनयन्तः एवमेश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्रानुरूपम् अश्विनो व्यार्तम् इष्टं मणिषाणाम् अमं मणिषाणाम् सर्वं मणिषाणाम् ॐ दच्चं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वं जिगात भेषजम् शं नो अस्तु द्विपदीः शं चतुष्पदी ॐ शान्तिः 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 हरिः ओम् साक्षात् श्रीवत्सवक्षिषेक्षमङ्गला सर्वे शास्त्रीरङ्गे सायमङ्गलम् सोच्चमालगा बन्धगन्धबन्धर जष्णवे विष्णुजाय गोदाय नित्यमङ्गलम् नीलाचलमासाय नित्याय परमात्मने सुभद्रा प्राणनाथाय जगन्नाथाय मङ्गलम् मङ्गलाचादनपरिमदाचार्य पुरोगमै सर्वै च पूर्वैराचार्यै सकृदायास्तु मङ्गलम्।